इयम् आकाशवाणी दिल्ली केन्द्रं संस्कृतसौरभ कार्यक्रमान्तर्गत संस्कृतश्लोक का युवपीढ़ी पर प्रभाव इत्यस्मिन् विषये अद्य चर्चा क्रियते। वार्ताकारः विश्वप्रकाश समनः। सत्पक्षप्रसारस्वसत्तां परिमलप्रोदोदबद्धोत्सवो विम्लनोन विमर्दने अमृतरस प्रस्यन्दमाद्वीकभूः इसशेषा निवेशितः पदयुगे भृङ्गायमानां भ्रमात् चेतो मे रमयत्वविज्ञामनागो न्यायप्रसून्नाञ्जलिः। नूतन जलाधार रुचये गोपवधूटि दुकूलचौराय तस्मै कृष्णाय नमः संसार महीरूहस्य बीजाय। इह दुःखपङ्क निमग्ने अस्मिन् संसारे जनन मरणादि नाना हेतुभिः दुःखम् अनुभवतां मानवानां दुःखोपसराय सुखप्राप्ते च अपवर्गप्राप्तिरेव अन्तिमोपायः इति विचिन्त्य अस्माकं मुनिवर्याः आचार्यवर्याः बहूनि शास्त्राणि श्लोकानि इत्यादयः निर्मितानि। तत्र विशेषरूपेण षड्दर्शनानि न्याय वैशेषिक सांख्य योग पूर्वमीमांसा उत्तरमीमांसा भगवद्गीता उपनिषत् वेदादिकम् एतादृश बहूनि विषयानि पद्यरूपेण सन्ति संस्कृतभाषायाम्। अत्र अयं विषयः ज्ञातव्यं, संस्कृतभाषा एका भाषा इति। यादृशरीत्या आङ्ग्लभाषायां फिजिक्स् बयालजि क्वाण्टम् मेकानिक्स् एतत् सर्वं भवन्ति, तादृशरीत्या एव संस्कृतभाषायामपि लाजिक् एपिस्टेमालजि न्यायशास्त्रं विज्ञानशास्त्रं सैन्स् ज्योतिषं मैथमेटिक्स् एतत् सर्वमस्ति। अत्र अयं विषयः ज्ञातव्यं यत् सर्वे इदानीं ये युवजनाः सन्ति ते चिन्तयन्ति संस्कृतं नाम केवलं नीतिश्लोकादिकम् अथवा किम् उच्यते तत् एतादृश हितोपदेशादिकम् अथवा यत् वस्तुतः नार्मल् ज्ञानमस्ति तदेव इति स्वीक्रियते। परन्तु तत्र संस्कृतभाषायां बहूनि निगूढविषयानि सन्ति। इति उदाहरणार्थं न तु केवलं यूनां कृते ज्ञानवर्धकं भवन्ति, परन्तु एते विषयानि ते आधुनिकविज्ञानविषयेपि यत् इदानीम् आधुनिकवैज्ञानिकाः यत्र IIT मध्ये वा अथवा यत्र कुत्रचित् वैज्ञानिकक्षेत्रे यत् रिसर्च् भविष्यति यत् संशोधनादिकं भवति तत्रापि संस्कृतश्लोकासु तेषां विषयकज्ञानमस्ति। उदाहरणार्थम् अथवा संस्कृतन्यायसिद्धान्तमुक्तावल्याम् उक्तम् एवं तर्कसङ्ग्रहे च आद्यपतन असमवायिकारणं गुरुत्वम् इति। इत्युक्ते यत् प्रथमकारणं भवति तत् गुरुत्वम् इति सम्यक् रूपेण प्रतिपादितवन्तः आचार्याः। यत् अस्माभिः पठन्ति न्यूटन् सः उक्तवान् किम् इत्युक्ते ग्राविटेशन् थीरी, तत् आद्यपतनं द फस्ट् फाल् आफ् एनिथिङ्ग् ईस् बिकास् आफ् ग्राविटेशन् एतत् उक्तं प्रथमं कणादमहोदयेन। तदपि श्लोकादिरूपेण अस्माकं तदारम्भे एव यदि वक्तव्यं चेत् यत् इक्वेशन्स् आफ् मोशन्स् उच्यते v = u + at s = ut + ½ at स्क्वायर v स्क्वायर - u स्क्वायर = 2as इत्यादि विषयानि एतादृश श्लोकात् एव यत् डिरैव् कर्तुं शक्यते इति वक्तुं शक्यते। किमर्थमिति चेत् विस्कासिटी विषये आद्यसन्दन असमवायिकारणं द्रवत्वम् एवं रीत्या यत् नूतनं रिसर्च् अस्ति क्वाण्टम् मेकानिक्स् विषये वा यत् क्वाण्टम् डबल् स्लिट् एक्स्पेरिमेण्ट् अस्ति अयं विषये तत्र अन्यः विषयः यत् ज्ञातव्यम् इति चेत् विशेषरूपेण यत् निगूढरूपेण अथवा संक्षिप्तरूपेण श्लोकप्रयोगात् एव यत् वक्तव्यम् इत्युक्ते शास्त्रज्ञानाम् अथवा मुनीनां यत् मनसि निधाय अस्माभिः ज्ञायते एव एकश्लोकप्रयोगात् एव तत् विषयक सम्पूर्णज्ञानम् अथवा शास्त्रविषयकसम्पूर्णज्ञानं प्रतिपादयितुं शक्यते इति सत्यं। किमर्थमिति चेत् यदि अस्माभिः पश्यामः न्यायकुसुमाञ्जलि पञ्चमस्तबक प्रथमश्लोके उक्तवन्तः आचार्यैः कार्यायोजनधृत्यादेः पदात् प्रत्ययतः श्रुतेः वाक्यात् संख्याविशेषाच्च साध्यो विश्वविदव्यायः इति। एतादृश सामान्य श्लोकप्रयोगात् आचार्यैः एवं प्रतिपादितवन्तः कथम् ईश्वरस्य जगत्कारणत्वम् उदाहरणार्थं ते प्रतिपादयन्ति कार्यायोजनधृत्यादेः पदात् प्रत्ययतः श्रुतेः वाक्यात् संख्याविशेषाच्च साध्यो विश्वविदव्यायः इति श्लोकात्
क्षित्यं कुरादिकं सकर्तुकं कार्यत्वात् घटवत् इत्याकारक अनुमानप्रयोगः भवितुम् अर्हति। एवं गुरुत्ववत्तां पतनाभावः पतनप्रतिबन्धकप्रयत्नप्रयुज्यः धृतित्वात् ब्रह्माण्डनाशः प्रयत्नजन्यः नाशत्वात् वेदः पौरुषेयं वाक्यत्वात् महाभारतादिवत्। एतादृशरीत्या बहवः विषयाः तत्र निगूढरूपेण एतादृशश्लोकप्रयोगात् एव तत्र प्रतिपादयितुं शक्यते। तदपि अयं विषयः इदानीं 21st सेञ्चुरी मध्ये युवजनानां कृते ईश्वरविषये किमर्थम् ईश्वरविषये मया आगतम् इति चेत् ईश्वरविषये संशयादिकम् अस्ति। ईश्वरः अस्ति वा, ईश्वरः नास्ति वा, कः ईश्वरः इत्यादिकम् एतादृशविषयसम्बद्धाः इत्युक्ते षड्दर्शनानि सम्यक् रूपेण प्रतिपादयन्ति कः ईश्वरः इति। किमर्थम् इत्युक्ते अद्य यत् अस्माकं भारतीयचिन्तनपरम्परा अस्ति तत् अतीव सरल एवं सच्च दृक्पथरूपेण एव आसीत्। and Indian society was one of the freest and it possesses lot of information and knowledge which is not known to the then existing world. तत् मया किमर्थम् उक्तम् इति चेत् एतादृश विषयानि इदानीम् अस्माभिः नैव पठन्ति न वा अथवा जानन्ति इत्यतः तत्र विशेषश्रद्धा यत्किमपि ईश्वरविषये वा भवतु। एवम् इतः प्राक् मया यदुक्तं यत् न्यायदर्शने एते प्रतिपादितवन्तः आदौ परमाणुवः सन्ति, ते परमाणुवः नित्याः इति स्वीक्रियते। परमाणुवः नित्याः इत्यस्य को अर्थः इत्युक्ते तेषां नाशः न भवति। एतदेव ऐन्स्टैन् महाभागाः प्रतिपादितवन्तः मैटर कैन नेदर बी क्रिएटेड नॉट डिस्ट्रॉयड। यावत् पर्यन्तम् अस्माभिः तद्विषयक श्लोकादिकम् अस्माभिः न ज्ञायते तावत् पर्यन्तम् एतादृश ज्ञानम् अस्माकं शास्त्रेषु अस्ति इत्येव ज्ञातुं न शक्यते। एवं न्यायेन इत्थं प्रतिपादितम् आदौ परमाणुवः आसन्, तदनन्तरम् ईश्वर इच्छाबलात् परमाणुद्वय संयोगः, तदनन्तरं द्वनुकादेः उत्पत्ति, तदनन्तरं तृणुक चतुरणुक इत्यादिकम् इत्यादिरीत्या अभवत्। अत्र एवं स्वीक्रियते ईश्वरविषये तत्र किमर्थं किञ्चित् श्रद्धा ईश्वरविषये स्वीकृत्य आगच्छामि इति चेत् यादृशभावः इदानीं युवजनानां कृते अस्ति ईश्वरविषये तत् सम्यक् नास्ति इति वक्तुं शक्यते। एवं रीत्या न वदामि यदा सर्वेपि उच्यन्ति इदानीं युवजनाः सम्यक् नास्ति, एतत् नास्ति, एवं रीत्या न भवितव्यम् एतत् न वदामि, परन्तु विशेषरूपेण अस्मिन् विषये किमर्थम् इत्युक्ते एथिइजम् इति निरीश्वरवादः यत् उच्यते तद् इदानीं युवजनेषु अधिकम् अस्ति इति प्यूर् रिसर्च् द्वारा अस्माभिः ज्ञातुं शक्यते। परन्तु यावत् पर्यन्तं कः ईश्वरः इत्येव न ज्ञायते तावत् पर्यन्तं कथम् एतत् वक्तुं शक्यते ईश्वरः अस्ति वा न वा इति। इत्यतः यावत् पर्यन्तं सत्यज्ञानम् ईश्वरविषयकसत्यज्ञानं न भवति तावत् पर्यन्तम् अस्माकं यूत् यत् उच्यते ते सम्यक् मार्गेण गन्तुं न शक्यते। इत्यतः एव अयं विषयः ज्ञातव्यं। न तु केवलं हितोपदेशः नीतिश्लोकाः एतदेव भवन्ति संस्कृतनये, परन्तु वैज्ञानिकसम्बन्धः ईश्वरसम्बन्धः इत्युक्ते सच्चीश्वरसम्बन्धः श्लोकादिकमपि संस्कृतनये भवन्ति। एतावत् पर्यन्तं यूनां कृते संस्कृतश्लोकानां प्रभावः इति विषयः श्रुतवन्तः। वार्ताकारः विश्वप्रकाशसम्मनः। नमस्कारः।